सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि भवतां सर्वेषां हार्दं स्वागतं व्याहृत्य एसएसबी पीजीटी संस्कृतपाठ्यक्रमस्य आधारेण अद्य तृतीयम् आदर्शप्रश्नपत्रं प्रस्तौमि। अस्मिन् प्रश्नपत्रे विशेषरूपेण भाषाविज्ञानस्य एव प्रश्नाः सन्ति। लिङ्ग्विस्टिक् इत्यस्य एव फिलियोलॉजी यद्वर्तते अस्माकं पाठ्यक्रमे तस्य एव प्रश्नाः अत्र सन्ति। तर्हि चलतु आरभामहे। अहं चिन्तयामि इमे प्रश्नाः भवतां परीक्षायै उपयोगिनः स्युः, अतः भवन्तः ससावधानम् अवलोकयन्तु। तर्हि तत्र प्रथमः तावत् प्रश्नः, अत्र 20 प्रश्नाः अत्र सन्ति अस्मिन् प्रश्नपत्रे, परन्तु प्रत्येकमपि प्रश्नः परीक्षायै उपयोगी अस्ति, अतः किञ्चित् भवन्तः सावधानतया पश्यन्तु। तर्हि तत्र प्रथमः प्रश्नः अस्ति, भाषाणां विभाजनं कतिधा क्रियते? तत्र भाषाणां यद् विभाजनं क्रियते, भाषाविभागः, तत्र भाषाविभागः त्रिधा, द्विधा, पञ्चधा, चतुर्धा, कतिधा क्रियते? तर्हि तत्र द्विधा विभाजनं क्रियते। प्रथमं भवति आकृतिमूलकवर्गीकरणं, पुनः तत्र पारिवारिकवर्गीकरणं। तर्हि एतस्य सम्यक् उत्तरं भविष्यति द्विधा। अयोगात्मकभाषावर्गस्य प्रतिनिधिभाषा का? अयोगात्मक इति अस्ति। तर्हि तत्र आकृतिमूलकवर्गीकरणे अयोगात्मक योगात्मक इति भेदद्वयम् आदौ भवति। तर्हि तत्र अयोगात्मकभाषावर्गस्य प्रतिनिधिभाषा भवति का? प्रतिनिधिभाषा इति उच्यते। तर्हि प्रतिनिधिभाषा भवति अत्र चीनी भाषा, तिब्बती अपि अस्ति, परन्तु प्रतिनिधिभाषा भवति चीनी भाषा, अर्थात् चैनीस् लाङ्ग्वेज् वर्तते अयोगात्मकभाषावर्गस्य प्रतिनिधिभाषा। योगात्मकभाषायाः भेदः नास्ति इति प्रश्नः। एतेषु योगात्मकभाषायाः भेदः न वर्तते। तर्हि अत्रैव ज्ञातं भवति योगात्मकभाषायाः तत्र भेदत्रयं वर्तते। तर्हि तत्र के ते भेदाः? अश्लिष्ट, श्लिष्ट, प्रश्लिष्ट इति भेदत्रयम् अस्ति, परन्तु संश्लिष्ट इति भेदः न वर्तते। तर्हि योगात्मकभाषायाः भेदः नास्ति इत्यस्य सम्यक् उत्तरं भवति संश्लिष्टः। तदनु प्रश्नः वर्तते, श्लिष्टयोगात्मकः वर्तते। तर्हि पश्यतु, एतादृशः प्रश्नः यदा आगच्छति अस्माभिः किञ्चित् सावधानरूपेण विचिन्त्य एव उत्तरं प्रदेयं। श्लिष्टयोगः, तर्हि श्लिष्टयोगात्मकः कीदृशः भवति? तत्र कस्य प्रधानता वर्तते? तर्हि श्लिष्टयोगात्मकः यः भवति तत्र प्रधानता भवति विभक्तेः। यत्र विभक्तिप्रधानः भवति तत्र श्लिष्टयोगात्मकः वर्तते। तर्हि विभक्तिप्रधानः वर्तते श्लिष्टयोगात्मकभाषा। तदनु प्रश्नः अस्ति, अश्लिष्टयोगात्मकः कीदृशः? अश्लिष्टयोगात्मकः वर्तते। तर्हि अश्लिष्टयोगात्मके तत्र प्रधानता भवति प्रत्ययस्य। तर्हि प्रत्ययप्रधानः भवति अश्लिष्टयोगात्मकः। एतादृशः एव प्रश्नः आगमिष्यति, अतः किञ्चित् अस्माभिः सावधानं भवेत्, अर्थात् वयं सावधानतया सर्वान् प्रश्नान् अवलोकयामः। तदनन्तरं प्रश्नः अस्ति, प्रश्लिष्टयोगात्मकः वर्तते। तर्हि अत्र प्रश्लिष्टयोगात्मकः, पश्यतु, अहं पूर्वमेव उक्तवान् भेदत्रयमस्ति। तर्हि तत्र योगात्मकस्य अश्लिष्ट, श्लिष्ट, प्रश्लिष्ट इति भेदत्रयं। तर्हि तत्र प्रश्लिष्टयोगात्मके प्रधानता कस्य भवति? समासप्रधानं भवति। तर्हि समासप्रधानः यत्र तत्र प्रश्लिष्टयोगात्मकः। बहु सरलः प्रश्नः। तदनु प्रश्नः अस्ति, अन्तर्मुखी श्लिष्टवर्गस्य प्रतिनिधि। अन्तर्मुखी, गतप्रश्नपत्रे वयं
पठितवन्तः बहिर्मुखी श्लिष्टप्रधानभाषा भवति संस्कृतं प्रतिनिधिभाषा। तथैव अन्तर्मुखी श्लिष्टवर्गस्य प्रतिनिधि का? तर्हि अन्तर्मुखी श्लिष्टवर्गस्य प्रतिनिधिभाषा भवति अरवी। तमिल तेलुगु कन्नड मलायलं प्रभृतयः, पश्यतु द्राविडभाषा अत्र अपि सन्ति। दक्षिणभारतीयाः भाषाः कीदृशाः भवन्ति? वस्तुतः एताः भाषाः योगात्मकः एव, अश्लिष्टयोगात्मके एतासां ग्रहणं भवति। परन्तु तत्र अश्लिष्टयोगात्मकस्य चतस्रः तत्र नाम शाखाः सन्ति, अर्थात् चत्वारः भेदाः वर्तन्ते अश्लिष्टयोगात्मके। यथा पूर्वयोगात्मक, मध्ययोगात्मक, अन्तयोगात्मक, पूर्वान्तयोगात्मक। तर्हि पूर्वयोगात्मक नाम किं? यत्र प्रत्ययः प्रकृतेः पूर्वं भवति। यदि प्रकृतेः पूर्वम् एव प्रत्ययः भवति तत्र किं भवति? पूर्वयोगात्मक। यदि तत्र प्रकृति मध्ये एव योगः भवति प्रत्ययस्य तर्हि तत्र मध्ययोगात्मक। प्रकृतेः अन्ते अर्थात् आदौ प्रकृति भवति, तदनन्तरं यदि प्रत्ययः भवति तर्हि तत्र अन्तयोगात्मक भवति। पुनः पूर्वान्तयोगात्मक नाम अत्र यदि प्रकृतिः भवति तस्य पूर्वम् अपि परम् अपि यदि प्रत्ययः विधीयते तर्हि तत्र पूर्वान्तयोगात्मकः भवति। तर्हि अत्र तमिल तेलुगु कन्नड मलयालं प्रभृतयः कीदृशाः भवन्ति? अन्तयोगात्मकभाषाः भवन्ति। ध्वनिनियमस्य प्रवर्तकः न वर्तते। पश्यतु, एवं प्रश्नः भवति। तर्हि ध्वनिनियमस्य प्रवर्तकः नास्ति इति तर्हि साधारणतः प्राधान्येन वयं तत्र त्रीण्येव नियमान् अवलोकयामः। यथा ग्रीम् नियमः वर्तते, ग्रास्मान् नियमः वर्तते, वर्नर् नियमः वर्तते। परन्तु वेवर् इत्यस्य नियमः नास्ति। तर्हि ध्वनिनियमस्य प्रवर्तकः नास्ति कः? वेवर् महोदयः। भारोपीयभाषापरिवारस्य शतं वर्गे न गण्यते। तत्र भारोपीयभाषापरिवारः अस्ति, तस्य भारोपीयभाषापरिवारस्य तत्र केण्टुं वर्ग पुनः शतं वर्ग, शतं पुनः केण्टुम् इति वर्गद्वयं वर्तते। तर्हि शतं वर्ग केण्टुं वर्ग इति विभाजनं प्रोफेसर् अस्कोली महोदयेन कृतं। कः कृतवान् केण्टुं पुनः शतम् इति विभागः चेत् तस्य नाम भवति प्रोफेसर् अस्कोली। तर्हि तत्र शतं वर्गे का भाषा न गण्यते इति प्रश्नः। तर्हि शतं वर्गे कस्याः भाषायाः गणना न भवति? तर्हि एतस्य सम्यक् उत्तरं भविष्यति ग्रीक् भाषा। तर्हि संस्कृतं शतं वर्गे आगच्छति, एतत् स्मरतु। संस्कृतं कुत्र आगच्छति इति अस्माभिः स्मरणीयं। भारोपीयभाषापरिवारे तत्र शतं वर्गे संस्कृतस्य गणना भवति। हिन्दी अपि तत्र गणना भवति, हिन्दीभाषायाः अवेस्तायाः अपि गणना भवति। परन्तु ग्रीक् भाषा तत्र शतं वर्गे नागच्छति। तर्हि ग्रीक् भाषा कुत्र आगमिष्यति? केण्टुं वर्गे। तर्हि अत्र प्रश्नस्य उत्तरं भविष्यति ग्रीक्, यतोहि शतं वर्गे ग्रीक् भाषा न गण्यते। तदनु प्रश्नः अस्ति भारोपीयभाषापरिवारस्य केण्टुं वर्गे न गण्यते। केण्टुं वर्गस्य भाषाः काः? अत्र केण्टुं वर्गे कस्याः गणना न भवति? तत्र इटालियन् भवति केण्टुं वर्गे, जर्मन् भाषा भवति केण्टुं वर्गे, पुनः लैटिन् भाषा भवति केण्टुं वर्गे, ग्रीक् भवति केण्टुं वर्गे, पुनः तत्र फ्रेञ्च् भाषा भवति केण्टुं वर्गे, परन्तु फार्सी भाषा केण्टुं वर्गे नास्ति। तर्हि फार्सी भाषा कुत्र भविष्यति? शतं वर्गे। तर्हि एतस्य सम्यक् उत्तरं भवति फार्सी। तदनु प्रश्नः अस्ति भाषाविज्ञानदृष्ट्या अर्धस्वरः वर्तते। अर्धस्वरः कः भाषाविज्ञानदृष्ट्या? एतादृशः प्रश्नः अस्माभिः अवश्यं तत्र अवलोकनीयः, यतोहि व्याकरणसम्बद्धः एव प्रश्नः। परन्तु वयं यथा व्याकरणे पठामः तत्र भाषाविज्ञाने कश्चन नाम तत्र भिन्नः परिलक्ष्यते अथवा कुत्रचित् भिन्नता दृश्यते। तर्हि तत्र अर्धस्वरः कः भवति भाषाविज्ञानदृष्ट्या? तर्हि अत्र स्वर
द्वयं यदि व्याकरणदृष्ट्या वयं पश्यामः, परन्तु अर्धस्वरः कः? तर्हि अर्धस्वर वयम् अर्धमात्रा इति जानीमः, व्यञ्जनं चार्धमात्रकम् इति उच्यते, परन्तु अर्धस्वरः कः इति चेत् वकारः अर्धस्वरः भवति। तत्र य पुनः व इत्यस्य अर्धस्वरत्वेन गणना भवति। भाषाविज्ञानदृष्ट्या उत्क्षिप्तव्यञ्जनं वर्तते। उत्क्षिप्तव्यञ्जनं पश्यतु, उत्क्षिप्तव्यञ्जनं किं? प भवति, ङ भवति, ढ भवति, ह भवति। तर्हि उत्क्षिप्तव्यञ्जनं तत्र भाषाविज्ञाने द्वयं वर्तते, यथा अड पुनः ढ इति एवं। तर्हि एतस्य सम्यक् उत्तरं भवति ढ। एकैकस्य हि शब्दस्य बहवो अपभ्रंशाः इति कस्य उक्तिः? पश्यतु, उक्तिः अपि वर्तते। तत्र एकैकस्य हि शब्दस्य बहवः अपभ्रंशाः इति कस्य वचनम् इदं? पतञ्जलेः वचनं। महाभाष्यस्य प्रथमाह्निके एव पस्पसाह्निके पतञ्जलिना प्रोक्तं वर्तते। तर्हि तस्य सम्यक् उत्तरं भवति पतञ्जलेः। ध्वनिपरिवर्तनस्य आभ्यन्तरकारणं न वर्तते। तर्हि तत्र ध्वनिपरिवर्तनस्य कति कारणानि भवन्ति? कारणद्वयम्, आभ्यन्तरकारणं बाह्यकारणं। तर्हि तत्र आभ्यन्तरकारणं न वर्तते इति अस्ति। तर्हि प्रयत्नलाघवः अथवा मुखसुखः तत्र भवति चेत्, अशिक्षा, शीघ्रभाषणं, तत्र भावावेशः, कृत्रिमता, बलाघातः, एतत् सर्वमपि तत्र आभ्यन्तरकारणं भवति। परन्तु सादृश्यं, भौगोलिकप्रभावः, सामाजिकराजनीतिकपरिस्थितयः, लिपिदोषः, अन्यासां भाषाणां प्रभावः, एतत् सर्वं भवति बाह्यकारणं। तर्हि एतस्य सम्यक् उत्तरं भवति सादृश्यं। तर्हि ध्वनिपरिवर्तने बाह्यकारणानि अपि भवन्ति, आभ्यन्तरकारणानि अपि भवन्ति। ध्वनिपरिवर्तनस्य सर्वप्रमुखकारणं किं? प्रयत्नलाघवः, कृत्रिमता, बलाघातः, लिपिदोषः। तर्हि तत्र ध्वनिपरिवर्तनस्य सर्वप्रमुखकारणम्, अर्थात् यत्र नाम बहुधा प्राधान्यं वर्तते, येन एव तत्र ध्वनिपरिवर्तनं भवति, तर्हि सर्वप्रमुखकारणं भवति किं? प्रयत्नलाघवः, मुखसुखम् इति उच्यते। तर्हि प्रयत्नलाघवः सर्वप्रमुखकारणं भवति। भरसि इत्यस्य अवेस्तभाषायां कः प्रयोगः भवति? तर्हि भरसि इत्यस्य कः प्रयोगः? तर्हि अत्र भरसि इत्यस्य प्रयोगः भरहि, बरसि, बरहि, भरसि। तर्हि एतस्य सम्यक् उत्तरं भवति बरहि। तर्हि एतस्य सम्यक् उत्तरं बरहि। आर्यभाषापरिवारस्य भाषा न मन्यते। आर्यभाषापरिवारे कस्याः भाषायाः गणना न भवति? संस्कृतं, प्राकृतं, पाली, तामिल्। तर्हि एतस्य सम्यक् उत्तरं भवति तामिल्। तामिल् भाषा आर्यभाषापरिवारे न गण्यते। ध्वनिनियमेषु द्वितीयः वर्तते। द्वितीयः नियमः कः? तर्हि वयं जानीमः ग्रीम् नियमः, ग्रास्मान् नियमः, वर्नर् नियमः इति अस्ति। प्रथमः नियमः भवति ग्रीम् नियमः। तर्हि द्वितीयनियमः वर्तते ग्रास्मान् महोदयस्य नियमः। तर्हि एतस्य सम्यक् उत्तरं भवति ग्रास्मान् नियमः। पारिवारिकवर्गीकरणेन असम्बद्धं भवति। पारिवारिकवर्गीकरणं यथा भाषायाः तत्र वर्गीकरणं कृतं, तत्र आकृतिमूलावर्गीकरणं पुनः पारिवारिकवर्गीकरणं। तत्र पारिवारिकवर्गीकरणेन असम्बद्धं किं वर्तते? फलसाम्यं, पदसाम्यं, ध्वनिसाम्यम्, अर्थसाम्यम्। अर्थात् यत्र पारिवारिकवर्गीकरणं भवति तत्र अर्थसाम्यं भवति, ध्वनिसाम्यं भवति, पदसाम्यं भवति, परन्तु फलसाम्यं न भवति। तर्हि असम्बद्धं किं? फलसाम्यम्। एवं प्रकारेण एते 20 प्रश्नाः भवताम् SSB PGT परीक्षायाः कृते महत्त्वपूर्णाः वर्तन्ते। अन्येषाम् अपि परीक्षाणां कृते, यथा नेट् परीक्षायाः कृते, पुनः यत्र यत्र भाषाविज्ञानं भवति तत्र एतेषां प्रश्नानाम् अवश्यम् अवधानम् अस्माभिः देयम्। एतेषां प्रश्नानाम् अवलोकनेन वयं यदि एतान् प्रश्नान् आदाय भाषाविज्ञानम् अधिजिगमिष्यामः तर्हि निश्चयेन अस्माकं कृते लाभाय कल्पेत। अहं चिन्तयामि मदीयः प्रयासः भवतां कृते उपकाराय कल्पेत। यदि भवन्तः इच्छन्ति तर्हि एतत् अन्येषां परीक्षार्थिनां कृते प्रेषयन्तु।
येन सर्वेपि लाभान्विताः भविष्यन्ति। भवतां सर्वेषां कृते मदीयाः शुभकामनाः वितन्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। वयं पुनर्मिलामः। नमो नमः।